अथ पञ्चमः सर्गः। दृश्यमूकात्तु हनुमान् गत्वा तम् मलयम् गिरिम् आचचक्षे तदा वीरौ कपिराजाय राघवौ। अयम् रामो महाप्राज्ञसम्प्राप्तो दृढविक्रमः लक्ष्मणेन सह भ्रात्रा रामोऽयम् सत्यविक्रमः। इक्ष्वाकूणाम् कुले जातो रामो दशरथात्मजः धर्मे निगदितश्चैव पितुर्निर्देशकारकः राजसूयाश्वमेधैश्च वह्निर्येनाभितर्पितः दक्षिणाश्च तथोत्सृष्टा गावः शतसहस्रशः तपसा सत्यवाक्येन वसुधायेन पालिता स्त्रीहेतोस्तस्य पुत्रोऽयम् रामोऽरण्यम् समागतः तस्यास्य वसतोऽरण्ये नियतस्य महात्मनः रावणेन हृता भार्या सत्त्वाम् शरणमागतः भवता सत्यकामौ तौ भ्रातरौ रामलक्ष्मणौ प्रगृह्य चार्चयस्वैतौ पूजनीयतमाबुभौ। श्रुत्वा हनूमतो वाक्यम् सुग्रीवो वानराधिपः दर्शनीयतमो भूत्वा प्रीत्योवाच च राघवम् भवान् धर्मावनीतश्च सुतपाः सर्ववत्सलः आख्याता वायुपुत्रेण तत्त्वतो मे भवद्गुणाः तन्ममैवैष सत्कारो लाभश्चैवोत्तमः प्रभो यत्त्वमिच्छसि सौहार्दम् वानरेण मया सह रोचते यदि मे सख्यम् बाहुरेष प्रसारितः गृह्यताम् पाणिना पाणिर्मर्यादा बध्यताम् ध्रुवा। एतत्त्ववचनम् श्रुत्वा सुग्रीवस्य सुभाषितम् सम्प्रहृष्टमनाहस्तम् पीडयामास पाणिना हृष्टः सौहृदमालम्ब्य पर्यश्वजत पीडितम्। ततो हनूमान् सन्त्यज्य भिक्षुरूपमरिन्दमः काष्ठयोस्वेन रूपेण जनयामास पावकम् दीप्यमानम् ततो वह्निम् पुष्पैरभ्यर्च्य सत्कृतम् तयोर्मध्ये तु सुप्रीतो निदधौ सुसमाहितः ततोऽग्निम् दीप्यमानम् तौ चक्रतुश्च प्रदक्षिणम् सुग्रीवो राघवश्चैव वयस्यत्वमुपागतौ ततः सुप्रीतमनसौ तावुभौ हरिराघवौ अन्योन्यमभिवीक्षन्तौ न तृप्तिमभिजग्मतुः त्वम् वयस्योऽसि हृद्यो मे ह्येकम् दुःखम् सुकञ्चनौ। सुग्रीवो राघवम् वाक्यमित्युवाच प्रहृष्टवत् ततः सुपर्णबहुलाम् भङ्क्त्वा शाखाम् सुपुष्पिताम् सालस्यास्तीर्य सुग्रीवो निशसादस राघवः लक्ष्मणायात सम्भृष्टो हनुमान् मारुतात्मजः शाखाम् चन्दनवृक्षस्य ददौ परमपुष्पिताम् ततः प्रहृष्टः सुग्रीवः श्लक्ष्णम् मधुरया गिरा प्रत्युवाच तदा रामम् हर्षव्याकुललोचनः अहम् विनिकृतो रामचरामीह भयार्दितः हृतभार्यो वनेत्रस्तो दुर्गमेतदुपाश्रितः सोऽहम् त्रस्तो वने भीतो वसाम्युद्भ्राञ्च चेतनः वालिना निकृतो भ्रात्रा कृतवैरश्च राघव वालिनो मे महाभागभयात् तस्याभयम् कुरु कर्तुमर्हसि काकुत्स्थभयम् मे न भवेद्यथा एवमुक्तस्तु तेजस्वी धर्मज्ञो धर्मवत्सलः प्रत्यभाषत काकुत्स्थः सुग्रीवम् प्रहसन्निव उपकारफलम् मित्रम् विदितम् मे महाकपे वालिनम् तम् वधिष्यामि तव भार्यापहारिणम् अमोघाः सूर्यसङ्काशा ममे मे निशिताः शराः तस्मिन् वालिनि दुर्वृत्ते निपतिष्यन्ति वेगिताः कङ्कपत्रप्रतिच्छन्ना महेन्द्राशनिसन्निभाः तीक्ष्णाग्रारुजुपर्वाणः सरोषा भुजगा इव तमद्य वालिनम् पश्य तीक्ष्णैराशीविशोपमैः शरैर्विनिहतम् भूमौ प्रकीर्णमिव पर्वतम् स तु तद्वचनम् श्रुत्वा राघवस्यात्मनो हितम् सुग्रीवः परमप्रीतः परमम् वाक्यमब्रवीत् तव प्रसादेन नृसिंहवीरप्रियाम् च राज्यम् च समाप्नुयामहम् तथा कुरु त्वम् नरदेव वैरिणम् यथा न हिंस्यात् स पुनर्ममाग्रजम्
सीताकपीन्द्रक्षणदाचराणाम् राजीवहेमज्ज्वलनोपमानि सुग्रीव राम प्रणय प्रसङ्गे वामानि नेत्राणि समम् स्फुरन्ति। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 5मः सर्गः।